कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज। उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। मातः समस्त जगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते। श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले। विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे। आत्र्यादिसप्त ऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि। आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्ज भवषण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति। भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्लनरसीरुहनारिकेळा पूगद्रुमादिसुमनोहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमधकेलिशुकाः पठन्ति शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्रीप्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषासमग्रमसत्कृतचारुरम्यं शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाया निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदग्निविमध्यमाने घोषालयेषु दधिमन्थनतीव्रघोषाः रोषात्कलिं विदधते कुकुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्याः भेरीनिनादमिव बिभ्रति तीव्रनादं शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्रीश्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयाधिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरनेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रि नारायणाद्रिवृषभाद्रिवृषाद्रिमुख्याम् आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापराः शिवसुरेश कृशानुधर्मरक्षोऽम्बुनाथ पवमानधनाधिनाथाः बद्धाञ्जलिप्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। धाटीषु ते विहगराज मृगाधिराजा नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्धयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यशौरिस्वर्भानुकेतुदिविशत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। तत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनयाकुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां श्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्दे देवादिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तमवासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचिह्नचरणागतपारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहरसुन्दरदिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याणनिर्मलगुणाकरदिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठकोलनृसिंहवर्णिन् स्वामिन् परस्वथ तपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूपा श्रीवेङ्कटाचलपते तव सुप्रभातम्। ये लालवङ्गघनसारसुगन्धितीर्थं दिव्यं वियत्सरितु हेमघटेषु पूर्णं धृत्वाद्य वैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैः कुकुभो विहङ्गाः श्रीवैष्णवाः सततमर्धितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादया सुरवराः समहर्षयस्ते सन्तः सनन्दनमुखास्त्वथ योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्धसुलभां परमां प्रसूते। कमलाकुचचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिलदैवतमौलिमने शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमतेर्जनताभिमताधिकदानरतात् परदेवतया कथितान्निगमैः कमलादयितान्न परं कलये। कलवेणुरवावशगोपवधू शतकोटिवृतात् स्मरकोटिसमात् प्रतिपल्लविकाभिमतात् सुखदात् वसुदेवसुतान्न परं कलये। अभिरामगुणाकरदाशरथे जगदेकधनुर्धरधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दयाजलधे। अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहम् रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघसरम् असहाय रघुत्वमहन्यमहं न कदञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं न नाथो न नाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरतस्ते पदाम्भोजयुग्म प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषा न शेषान् विहितान् हरे। क्षमस्व त्वं क्षमस्व त्वं शेषशैलशिखामणे। ईशानं जगतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृतसर्वलोकसर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। आनूपुरार्चित सुजात सुगन्धिपुष्प सौरभ्य सौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्वरसान्द्ररागा सौरभ्य निर्भर सरोरुह साम्यवार्तां सम्यक्षु साहसपदेषु विलेलयन्तौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। रेखामयध्वज सुधाकलशातपत्रा वज्राङ्कुशाम्बुरः कल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मरागौ बाह्मैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांशुविरुदस्तशशाङ्कवासौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदि क्लममादधानौ कान्ताववाज्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। लक्ष्मीमही तदनुरूपनिजानुभावा नीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। नित्यानमद्विधिः शिवादिकिरीटकोटि प्रत्युक्तदीप्तनवरत्नमहाप्ररोहैः नीराजनविधिमुदारमुपादधानौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। विष्णोपदे परम इत्युदितप्रशंसौ यौ मध्व उत्स इति भोग्यतयाप्युपातौ भूयस्तथेति तव पाणितलौ प्रतिष्ठौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। मुन्मूर्ध्निकालियफणे विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरिसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। आव्लूनहृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। प्रायः प्रसन्नजनता प्रथमावगाह्यौ मातुः स्तनाविव शिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयार्द्रुदृगञ्चलेन साम्योपयन्तृमुनिना मम दर्शितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवद्य गुणाय तुभ्यं श्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रियः कान्ताय कल्याणनिधये निधयेर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकसभ्रू विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयवसौन्दर्यसम्पदे सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवद्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। कालतत्त्वविश्रान्तमात्मनामनुपश्यताम् अतृप्त्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दृश्यते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्या स्तरङ्गैरिव शीतलै आपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम्। स्रग्भूषाम्बरहेतीनां सुषमावहमूर्तये सर्वार्तिसमनायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुधरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। नमः श्रीवेङ्कटेशाय शुद्धज्ञानस्वरूपिणे वासुदेवाय शान्ताय वेङ्कटेशाय मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृपायास्तु मङ्गलम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। मातः समस्त जगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथ दयिते दयानिधे। आत्र्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्ज भवषण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्लनरसीरुहनारिकेळा पूगद्रुमादिसुमनोहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमधकेलिशुकाः पठन्ति शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्रीप्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषासमग्रमसत्कृतचारुरम्यं शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदग्निविमध्यमाने घोषालयेषु दधिमन्थनतीव्रघोषाः रोषात्कलिं विदधते कुकुभश्च कुम्भाः। शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्याः भेरीनिनादमिव बिभ्रति तीव्रनादम्। शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्रीश्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामिपुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयार्थिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरनेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रि नारायणाद्रिवृषभाद्रिवृषाद्रिमुख्याम् आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापराः शिवसुरेश कृशानुधर्मरक्षोऽम्बुनाथ पवमानधनाधिनाथाः बद्धाञ्जलिप्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। धाटीषु ते विहगराज मृगाधिराजा नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्धयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यशौरिस्वर्भानुकेतुदिविशत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। तत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनयाकुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां श्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्दे देवादिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तमवासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचिह्नचरणागतपारिजाता श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहरसुन्दरदिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याणनिर्मलगुणाकरदिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठकोलनृसिंहवर्णिन् स्वामिन् परस्वथ तपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूपा श्रीवेङ्कटाचलपते तव सुप्रभातम्। ये लालवङ्गघनसारसुगन्धितीर्थं दिव्यं वियत्सरितु हेमघटेषु पूर्णं धृत्वाद्यवैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैः कुकुभो विहङ्गाः श्रीवैष्णवाः सततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादया सुरवराः समहर्षयस्ते सन्तः सनन्दनमुखास्त्वथ योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्धसुलभां परमां प्रसूते। कमलाकुचचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो। कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिलदैवतमौलिमने। शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः। भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमतेर्जनताभिमताधिकदानरतात्। परदेवतया कथितान्निगमैः कमलादयितान्न परं कलये। कलवेणुरवावशगोपवधू शतकोटिवृतात् स्मरकोटिसमात्। प्रतिपल्लविकाभिमतात् सुखदात् वसुदेवसुतान्न परं कलये। अभिरामगुणाकरदाशरथे जगदेकधनुर्धरधीरमते। रघुनायक राम रमेश विभो वरदो भवदेव दयाजलधे। अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहम्। रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघसरम्। असहाय रघुत्वमहन्यमहं न कदञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं ननाथो ननाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरतस्ते पदाम्भोजयुग्म प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषा न शेषान् विहितान् हरे। क्षमस्व त्वं शेषशैलशिखामणे। ईशानं जगतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृतसर्वलोकसर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। आनूपुरार्चितसुजातसुगन्धिपुष्प सौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्वरसान्द्ररागा सौरभ्यनिर्भरसरोरुहसाम्यवार्तां सम्यक्षु साहसपदेषु विलेलयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वजसुधाकलशातपत्रा वज्राङ्कुशाम्बुरः कल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मरागौ बाह्मैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांशुविरुदस्तशशाङ्कवासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदि क्लममादधानौ कान्ताववाज्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमही तदनुरूपनिजानुभावा नीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। नित्यानमद्विधिः शिवादिकिरीटकोटि प्रत्युक्तदीप्तनवरत्नमहाप्ररोहैः नीराजनविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णोपदे परम इत्युदितप्रशंसौ यौ मध्व उत्स इति भोग्यतयाप्युपातौ भूयस्तथेति तव पाणितलौ प्रतिष्ठौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। मुन्मूर्ध्निकालियफणे विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरिसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। आव्लूनहृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्रायः प्रसन्नजनता प्रथमावगाह्यौ मातुः स्तनाविव शिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयार्तृदृगञ्चलेन साम्योपयन्तृमुनिना मम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवद्य गुणाय तुभ्यं स्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रियः कान्ताय कल्याणनिधये निधयेर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकसभ्रू विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयवसौन्दर्यसम्पदे सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवद्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। कालतत्त्वविश्रान्तमात्मनामनुपश्यताम् अतृप्त्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दृश्यते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्या स्तरङ्गैरिव शीतलै आपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम्। स्रग्भूषाम्बरहेतीनां सुषमावहमूर्तये सर्वार्तिसमनायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुधरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। नमः श्रीवेङ्कटेशाय शुद्धज्ञानस्वरूपिणे वासुदेवाय शान्ताय वेङ्कटेशाय मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृपायास्तु मङ्गलम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज। उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। मातः समस्त जगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते। श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले। विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे। आत्र्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि। आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्ज भवषण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति। भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत्प्रफुल्लनरसीरुहनारिकेळा पूगद्रुमादिसुमनोहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमधकेलिशुकाः पठन्ति शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्रीप्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषासमग्रमसत्कृतचारुरम्यं शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदग्निविमध्यमाने घोषालयेषु दधिमन्थनतीव्रघोषाः रोषात्कलिं विदधते कुकुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्याः भेरीनिनादमिव बिभ्रति तीव्रनादं शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्रीश्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयाधिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरनेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रि नारायणाद्रिवृषभाद्रिवृषाद्रिमुख्याम् आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवापराः शिवसुरेशकृशानुधर्मरक्षोऽम्बुनाथ पवमानधनाधिनाथाः बद्धाञ्जलिप्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। धाटीषु ते विहगराजमृगाधिराजा नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्धयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यशौरिस्वर्भानुकेतुदिविशत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। तत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनयाकुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां श्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते। श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायक दयादिगुणामृताब्दे देवादिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्त गरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभ पुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणे श्रीवत्सचिह्न चरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुह कुट्मललोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठकोल नृसिंहवर्णिन् स्वामिन् परस्वथ तपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूपा श्रीवेङ्कटाचलपते तव सुप्रभातम्। ये लालवङ्गघनसार सुगन्धितीर्थं दिव्यं वियत्सरितु हेम घटेषु पूर्णं धृत्वाद्य वैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैः कुकुभो विहङ्गाः श्रीवैष्णवाः सततमर्थितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादया सुरवराः समहर्षयस्ते सन्तः सनन्दनमुखास्त्वथ योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्य निजवैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्धसुलभां परमां प्रसूते। कमलाकुचचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमने शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमतेर्जनताभिमताधिकदानरतात् परदेवतया कथितान्निगमैः कमलादयितान्न परं कलये। कलवेणुरवावशगोपवधू शतकोटिवृतात् स्मरकोटिसमात् प्रतिपल्लविकाभिमतात् सुखदात् वसुदेवसुतान्न परं कलये। अभिरामगुणाकरदाशरथे जगदेकधनुर्धरधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दयाजलधे। अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहम् रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघसरम् असहाय रघुत्वमहन्यमहं न कदञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं ननाथो ननाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरतस्ते पदाम्भोजयुग्म प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषा न शेषान् विहितान् हरे। क्षमस्व त्वं शेषशैलशिखामणे। ईशानं जगतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृत सर्वलोक सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रित पारिजात श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। आनूपुरार्चित सुजात सुगन्धि पुष्प सौरभ्य सौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्वरसान्द्ररागा सौरभ्य निर्भर सरोरुह साम्यवार्तां सम्यक्षु साहसपदेषु विलेलयन्तौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। रेखामयध्वज सुधाकलशातपत्रा वज्राङ्कुशाम्बुरः कल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मरागौ बाह्मैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांशुविरुदस्तशशाङ्कवासौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदि क्लममादधानौ कान्ताववाज्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। लक्ष्मीमही तदनुरूपनिजानुभावा नीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। नित्यानमद्विधिः शिवादिकिरीटकोटि प्रत्युक्तदीप्तनवरत्नमहाप्ररोहैः नीराजनविधिमुदारमुपादधानौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। विष्णोपदे परम इत्युदितप्रशंसौ यौ मध्व उत्स इति भोग्यतयाप्युपातौ भूयस्तथेति तव पाणितलौ प्रतिष्ठौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। मुन्मूर्ध्निकालियफणे विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरिसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। आव्लूनहृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। प्रायः प्रसन्नजनता प्रथमावगाह्यौ मातुः स्तनाविव शिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयार्तृदृगञ्चलेन साम्योपयन्तृमुनिना मम दर्शितौ ते श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवद्य गुणाय तुभ्यं श्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रियः कान्ताय कल्याणनिधये निधयेर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकसभ्रू विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयवसौन्दर्यसम्पदे सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवद्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। कालतत्त्वविश्रान्तमात्मनामनुपश्यताम् अतृप्त्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दृश्यते श्रीमद्वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्या स्तरङ्गैरिव शीतलै आपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम्। स्रग्भूषाम्बरहेतीनां सुषमावहमूर्तये सर्वार्तिसमनायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुदरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। नमः श्रीवेङ्कटेशाय शुद्धज्ञानस्वरूपिणे वासुदेवाय शान्ताय वेङ्कटेशाय मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृपायास्तु मङ्गलम्।